गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। आपदामपहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्यत्र्यम्बके देवी नारायणि नमोऽस्तुते। शान्तं पद्मासनस्थशशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहृतवहांसां कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। ॐ स्थिरस्तानुप्रवृद्धिमः प्रवरो वरदो वरः सर्वाता सर्वविख्याता सर्वसर्वकरो भवः जटी चर्मे शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तश्च निवृत्तश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् कचरो गोचरोर्दनः अविवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेष प्रच्छन्नः सर्वलोक प्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालो हन्तर्हितात्मा प्रसादो हयगद्दभिः पवित्रं च महां श्रीवा नियमो नियमाश्रितः सर्वकर्मा स्वयंभूता आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रसूर्यसन्निकेतुर्ग्रहो गृहपतिर्वरः अत्रिरत्न्या नमस्कर्ता मृगबाणार्पणोन्नगः महातपा घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्तनिमिषो नीलकण्ठः उमापतिः विश्वरूप स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपति द्विग्वासा काम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलधरो धन्वी बाणहस्तकपालवान् अशनी सदग्नि खड्गी पट्टसी चायुधि महान् स्रुवहस्तस्तरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुदीप्तः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डसर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपध्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्गा ऊर्ध्वसायी नवस्तलः त्रिजटी क्षीरवासाश्च रुद्रसेनापतिर्विभुः अहश्चरो नक्तञ्चरः तिग्ममन्यु सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहसार्दूलरूपश्च आर्द्रजन्माम्बरावृतः कालयोगी महानाद सर्वकामश्चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपाः पासो नित्यो गिरिरुहो नवः सहस्रहस्तो विजयो व्यवसायो ह्यतन्त्रितः अदर्शनो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मज्जमस्तथा तेजोपहारी बलः मुदितोद्धोजितोऽम्बरः
गंभीर घोषो गंभीरो गंभीर बलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्वा सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो भडवामुखः हुतासना महायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुंडी जटी ज्वाली मूर्तिजो मूर्तको बली वेलवी पडवी ताली खली काला कटंकटः नक्षत्र विग्रह मतिर्गुण बुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचन सुस्सरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतुर्यानिनादी च सर्वातोद्या परिग्रहः व्यालरूपो गुहावासी गुहो माली तरंगवित् त्रिदशः त्रिकालदृक्कर्मा सर्वबन्धविमोचनः बन्धनाश्वसुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वधातुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वाशवोमरः हायमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्पचीरा निवासनः मुख्यो मुख्यश्च देहश्च कावलिः सर्वकामदः सर्वकाला प्रसादश्च सुबलो बलरूपदृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति व्यवशः खगः रौद्ररूपोंशुरादित्यो बहुरश्मिषु वर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोका संवग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अधिदीप्तो विशाम्पतिः उन्मादो मदनः कामो यश्वत्तोत्तकरो यशः वामदेवश्च वामश्च प्रादक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो घवाम्पतिः वज्रहस्तस्य विष्खम्बी चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिंग चारुलिंगस्तदैव च लिंगाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासस्य कल्पश्च गौतमो धानिशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशवकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्मा बलवच्छक्र एव च नीतिर्हनीतिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसाद सुषप्नो दर्पणो दत्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दन महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वज्रस्वी धूमकेतनः नीनस्तधाङ्गलब्धश्च शोभनो निर्वग्रहः स्वस्तिदा स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णा सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्ता महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्टश्च महाहनुः महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्टश्च महामायप्पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकोशो महाजटः
प्रसन्नश्च प्रसादश्च प्रचयो गिरिसादनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अदर्वशेषसामस्य ऋक्सहस्रामितेक्षणः यजुःपादभुजो गुह्यप्रकाशो जङ्गमस्तदा अमोघार्धप्रसादश्च अभिगम्य सुदर्शनः उपकारः प्रियः शर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्तपति स्थिरः द्वादशश्चासनश्चाध्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मसयो भस्मगोप्ता भस्मभूतस्तरुर्गुणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्ना शुचिर्भूतनिषेवितः आश्रमस्तक्रियावस्तो विश्वकर्मा मतिर्वरः विशालशाकस्ताम्रोश्चो ह्यम्बुजालसु निश्चिलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्व्यो ह्यतिथि साशिक्ष्या सुविज्ञेयश्च शारदः परस्वधायुधो देवः अनुकारी शुभान्तवः तुम्बवीणो महाक्रोधः उद्वरेता जलेशयः उग्रो वंसकरो वंसो वंसनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलोन्नलः बन्धनो बन्धकर्ता च सुबन्धन विमोचनः सयज्ञारिः सकामारी महादंश्चो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करोत्तनः अमरेशो महादेवो विश्वदेवासुरारिः आहिर्बुद्ध्यो निलाभश्च चेकितानो हविस्तदा अजय कप्पा च कापाली त्रिसङ्गुरजतः शिवः धन्वन्तरिद्धूमकेतुस्कन्दो वैश्रवणस्तदा धाता शक्रश्च विष्णुश्च मित्रस्वाष्टा ध्रुवोदरः प्रभाव सर्वगो वायु अर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विरुवन्न विभावी च सर्वकामा गुणावहः पद्मनाभो महागर्भा चन्द्रवक्त्रो निलोन्नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी गुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पति देवदेवा सुखासक्ता सत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरि संश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्तकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजत्रु अलोलश्च महोषधः सिद्धार्थकारी सिद्धास्तश्चन्दो व्याकरणोत्तरः सिंहनाद सिंहदंश्च सिंहकः सिंहवाहनः प्रभावात्मा जगत्कालस्तालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रामनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघसंयतो ह्यश्वो भोजनप्राणधारणः ऋतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्भ्रोमो गोचर्मावसनो हरिः हिरण्यबाहुश्चित्तदा गुहापालप्रवेशिनां प्रकृष्टारिर्महाहर्षो चितकामोचितेन्द्रियः गान्धारश्च सुवासश्च तपश्शक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेश सर्वगन्धाशुकावहः तोरणस्तारणो वातः परिधिपतिकेचरः संयोगो वर्धनो वृद्धो यतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिपतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोदाहरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्चारदयोगी च सर्वयोगी महाबलः समाम्न्यायो समाम्न्यायस्ति तद्धेवो महारथः निजीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महान्नवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोदिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागाहनो वदः न्यायनिर्व
सर्वपणः पादः पंडितो ह्यचलोपमः बहुमालो महामाला शशिहरसुलोचनः विस्तारो लवणः कूपः त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विषग्गशुमुखः सर्वसर्वायुधशः निवेदनसखा जातः सुगन्धारो महातनुः गन्धपाली च भगवानुत्थानः सर्वकर्हणाम् मन्धानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालकरस्ताली ऊर्ध्वसंहननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुवो वज्री सतजिह्वा सहस्रपाद सहस्रमूर्ता देवेन्द्र सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिगकुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्ड विनिर्माता शतग्नि पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः कपचित् ब्रह्मगुद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा दिग्मतेजा स्वयंभुवः ऊर्ध्वकात्मा पशुपति वातरंहा मनोजवः चन्दनी पद्मनालाग्रा सुरभ्युत्तरणोन्नरः कर्णिकार महाशग्वी नीलमो निप्पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहाश्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गळः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्रक्ष्यो धर्मसाधारणोऽम्बरः चराचरात्मा सूक्ष्मात्मा अमृतो घोरुषेश्वरः सादर्विशशुरादित्यो विवश्वान् सवितामृतः व्यासस्सर्गः संक्षेपो विस्तरः पर्ययोन्नरः ऋतुसंवत्सरो मासः पक्षः संख्यासमापनः कलाकाष्ठालवा मात्रा मुहूर्तः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्सु निर्गमः सत्सद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकपरागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवश्चिद्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजोऽम्बरः इज्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः बुधोग्रावर सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री व्रासानां प्रभो व्ययः ओहाकान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो भब्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवच्चसः स्थावराणं पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूताद्धो चिन्त्य सत्यव्रतः शुचिः व्रतादिभा परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजसा श्रीमान् श्रीवर्धनो जगत् रवि सुधाकर वह्निलोचन रत्नकुण्डल भूषिणी प्रविमलम्बुगमम्मुनीलिडि भक्तजन चिन्तामणि అవని జనులకు కొంగుబంగ రైన దైవ శిఖామణి శివుని పట్టపురాణి గుణమణి శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా కలియుగంబున మానవలకును కల్పతరువై ఉండవా వెలయగను శ్రీ శిఖరమందున విభవమై వెలసిల్లవా ఆలసింపక భక్తవరులకు అష్ట సంపదలీయవా జిలుగు కుంకుమ కాంతి రేఖల
శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా అంగవంగ కళింగ కాశ్మీర్ ఆంధ్రదేశములందును పొంగుచును వరహాట కొంకణ పుణ్యభూములయందును రంగుగా కర్ణాటరాట మరాఠ దేశములందును శృంగిని దేశముల వెలసిన శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా అక్షయంబుగ కాశీలోపల అన్నపూర్ణ భవానివై సాక్షి గణపతి కన్న తన్నివి సద్గుణాన్విత సాంబవి మోక్షమొసగెడు కనక దుర్గవు మూల కారణ శక్తివి శిక్ష చేతువు ఘోర భవముల శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా ఉగ్రలోచన నటవధూమణి కోపుగలిగిన భామిని విగ్రహంబులకెల్లగనమై వెలయు శోభనకారిణి అగ్రపీఠమునందు వెలసిన ఆగమాత విచారిణి శీఘ్రముగను వరములిత్తువు శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా సోమశేఖరు పల్లవాధరి సుందరీ మణి ధీమణి కోమలాంగి కృపాపయోనిధి కుటిల కుంతల యోగిని నామనంబున బాయకుండుము నగకులేసుని నందిని సీమలోన ప్రసిద్ధికెక్కిన శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా భూతనాదుని వామ భాగము పొందుగా చేకొంటివా ఖ్యాతి అను శ్రీశైలమందు ప్రీతిగా నెలకొంటివా పాతకంబుల భారద్రోలుచు భక్తులను చేకొంటివా శ్వేతగిరిపై వెలసియున్న శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా వెళ్ళి విరిసెను నీ ప్రభావము విష్ణులోకమునందున పల్లవించెను నీదు భావము బ్రహ్మలోకమునందున తెల్లముగ కైలాసమందున నెల్లలోకములందున చెల్లునమ్మ త్రిలోకవాసిని శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా శ్రీగిరి భ్రమరాంబికా తరుణి శ్రీగిరి మల్లికార్జున దైవరాయల భామిని కరుణతో మమ్మేలు మమ్మ కల్పవృక్షము భృంగిని వరుసతో నీ అష్టకంబును వ్రాసి చదివిన వారికి సిరులు నీచెదనెల్ల కాలము శ్రీగిరి భ్రమరాంబికా శ్రీగిరి
भ्रमराम्बिका श्रीगिरि भ्रमराम्बिका। ॐ सर्वेऽत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात्। ॐ सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु। ॐ सर्वेऽत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात्। ॐ सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र सन्दतु। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय। ॐ सं नो मित्रः सं वरुणः सं नो भवत्वर्यमा सं नो इन्द्रो बृहस्पतिः सं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वाये त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वेषां स्वस्तिर्भवतु ॐ सर्वेषां शान्तिर्भवतु ॐ सर्वेषां पूर्णं भवतु। ॐ शान्ति शान्ति शान्तिः। ॐ हरिः ॐ तत्सत्। सर्वं श्रीकृष्णचरणारविन्दार्पणमस्तु। लोकाः समस्ताः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः।